श्रीचिदम्बरं नटराजस्तुतिः। श्रीप्रदोषस्तोत्रम्। नमस्ते रुद्रमन्यव उतोता इसवे नमः। नमस्ते अस्तु धन्वने कराभ्यां ते नमो नमः। या ते रुद्रशिवा तनु शान्ता तस्यै नमो नमः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय ते नमः। सहस्रपाणये तुभ्यं मेधुष्टमाय ते नमः। कपर्दिने नमस्तुभ्यं कालरूपाय ते नमः। नमस्ते चातशस्त्राय नमस्ते शूलपाणये। हिरण्यपाणये तुभ्यं हिरण्यपतये नमः। नमस्ते वृक्षरूपाय हरिकेशाय ते नमः। पशूनां पतये तुभ्यं पथीनां पतये नमः। पुष्टानां पतये तुभ्यं क्षेत्राणां पतये नमः। आतताविस्वरूपाय वनानां पतये नमः। रोहितायस्तपतये वृक्षाणां पतये नमः। नमस्ते मन्त्रिणे साक्षात् कक्षाणां पतये नमः। औषधीनां च पतये नमः साक्षात् परात्मने। उच्चैर्घोषाय देवाय पतीनां पतये नमः। सत्त्वानां पतये तुभ्यं घनानां पतये नमः। सहमानाय शान्ताय शङ्कराय नमो नमः। आधीनां पतये तुभ्यं व्याधीनां पतये नमः। ककुभाय नमस्तुभ्यं नमस्तेऽस्तु निसङ्गिणे। श्वेतानां पतये तुभ्यं धनानां पतये नमः। तस्कराणां नमस्तुभ्यं पतये पापहारिणे। वञ्चते परिवञ्चते स्थायुनां पतये नमः। नमो निचेरवे तुभ्यं अरण्यानां पतये नमः। उष्णीषिणे नमस्तुभ्यं नमस्ते परमात्मने। विस्तृताय नमस्तुभ्यं आसीनाय नमो नमः। शयनाय नमस्तुभ्यं सुसुप्ताय नमो नमः। प्रबुद्धाय नमस्तुभ्यं स्थिराय परमात्मने। सभारूपाय ते नित्यं सभाया पतये नमः। नमः शिवाय साम्बाय ब्रह्मणे सर्वसाक्षिणे। नमस्ते रुद्रमन्यव उतोता इसवे नमः। नमस्ते अस्तु धन्वने कराभ्यां ते नमो नमः। या ते रुद्रशिवा तनु शान्ता तस्यै नमो नमः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय ते नमः। सहस्रपाणये तुभ्यं मीधुष्टमाय ते नमः। कपर्दिने नमस्तुभ्यं कालरूपाय ते नमः। नमस्ते चातशस्त्राय नमस्ते शूलपाणये हिरण्यपाणये तुभ्यं हिरण्यपतये नमः। नमस्ते वृक्षरूपाय हरिकेशाय ते नमः। पशूनां पतये तुभ्यं पथीनां पतये नमः। पुष्टानां पतये तुभ्यं क्षेत्राणां पतये नमः। आतताविस्वरूपाय वनानां पतये नमः। रोहितायस्तपतये वृक्षाणां पतये नमः। नमस्ते मन्त्रिणे साक्षात् कक्षाणां पतये नमः। औषधीनां च पतये नमः साक्षात् परात्मने। उच्चैर्घोषाय देवाय पतीनां पतये नमः। सत्त्वानां पतये तुभ्यं घनानां पतये नमः। सहमानाय शान्ताय शङ्कराय नमो नमः। आधीनां पतये तुभ्यं व्याधीनां पतये नमः। ककुभाय नमस्तुभ्यं नमस्तेऽस्तु निसङ्गिणे। श्वेतानां पतये तुभ्यं धनानां पतये नमः। तस्कराणां नमस्तुभ्यं पतये पापहारिणे। वञ्चते परिवञ्चते स्थायुनां पतये नमः। नमो निचेरवे तुभ्यं अरण्यानां पतये नमः। उष्णीषिणे नमस्तुभ्यं नमस्ते परमात्मने। विस्तृताय नमस्तुभ्यं आसीनाय नमो नमः। शयनाय नमस्तुभ्यं सुसुप्ताय नमो नमः। प्रबुद्धाय नमस्तुभ्यं स्थिराय परमात्मने। सभारूपाय ते नित्यं सभाया पतये नमः। नमः शिवाय साम्बाय ब्रह्मणे सर्वसाक्षिणे। नमस्ते रुद्रमन्यव उतोत इसवे नमः। नमस्ते अस्तु धन्वने कराभ्यां ते नमो नमः। या ते रुद्रशिवा तनु शान्ता तस्यै नमो नमः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय ते नमः। सहस्रपाणये तुभ्यं मेधुष्टमाय ते नमः। कपर्दिने नमस्तुभ्यं कालरूपाय ते नमः। नमस्ते चातशस्त्राय नमस्ते शूलपाणये हिरण्यपाणये तुभ्यं हिरण्यपतये नमः। नमस्ते वृक्षरूपाय हरिकेशाय ते नमः। पशूनां पतये तुभ्यं पथीनां पतये नमः। पुष्टानां पतये तुभ्यं क्षेत्राणां पतये नमः। आतताविस्वरूपाय वनानां पतये नमः। रोहितायस्तपतये वृक्षाणां पतये नमः। नमस्ते मन्त्रिणे साक्षात् कक्षाणां पतये नमः। औषधीनां च पतये नमः साक्षात् परात्मने। उच्चैर्घोषाय देवाय पतीनां पतये नमः। सत्त्वानां पतये तुभ्यं घनानां पतये नमः। सहमानाय शान्ताय शङ्कराय नमो नमः। आधीनां पतये तुभ्यं व्याधीनां पतये नमः। ककुभाय नमस्तुभ्यं नमस्तेऽस्तु निसङ्गिणे। श्वेतानां पतये तुभ्यं धनानां पतये नमः। तस्कराणां नमस्तुभ्यं पतये पापहारिणे। वञ्चते परिवञ्चते स्थायुनां पतये नमः। नमो निचेरवे तुभ्यं अरण्यानां पतये नमः। उष्णीषिणे नमस्तुभ्यं नमस्ते परमात्मने। विस्तृताय नमस्तुभ्यं आसीनाय नमो नमः। शयनाय नमस्तुभ्यं सुसुप्ताय नमो नमः। प्रबुद्धाय नमस्तुभ्यं स्थिराय परमात्मने। सभारूपाय ते नित्यं सभाया पतये नमः। नमः शिवाय साम्बाय ब्रह्मणे सर्वसाक्षिणे। नमस्ते रुद्रमन्यव उतोत इसवे नमः। नमस्ते अस्तु धन्वने कराभ्यां ते नमो नमः। या ते रुद्रशिवा तनु शान्ता तस्यै नमो नमः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय ते नमः। सहस्रपाणये तुभ्यं मेधुष्टमाय ते नमः। कपर्दिने नमस्तुभ्यं कालरूपाय ते नमः। नमस्ते चातशस्त्राय नमस्ते शूलपाणये। हिरण्यपाणये तुभ्यं हिरण्यपतये नमः। नमस्ते वृक्षरूपाय हरिकेशाय ते नमः। पशूनां पतये तुभ्यं पथीनां पतये नमः। पुष्टानां पतये तुभ्यं क्षेत्राणां पतये नमः। आतताविस्वरूपाय वनानां पतये नमः। रोहितायस्तपतये वृक्षाणां पतये नमः। नमस्ते मन्त्रिणे साक्षात् कक्षाणां पतये नमः। औषधीनां च पतये नमः साक्षात् परात्मने। उच्चैर्घोषाय देवाय पतीनां पतये नमः। सत्त्वानां पतये तुभ्यं घनानां पतये नमः। सहमानाय शान्ताय शङ्कराय नमो नमः। आधीनां पतये तुभ्यं व्याधीनां पतये नमः। ककुभाय नमस्तुभ्यं नमस्तेऽस्तु निसङ्गिणे। श्वेतानां पतये तुभ्यं धनानां पतये नमः। तस्कराणां नमस्तुभ्यं पतये पापहारिणे। वञ्चते परिवञ्चते स्थायुनां पतये नमः। नमो निचेरवे तुभ्यं अरण्यानां पतये नमः। उष्णीषिणे नमस्तुभ्यं नमस्ते परमात्मने। विस्तृताय नमस्तुभ्यं आसीनाय नमो नमः। शयनाय नमस्तुभ्यं सुसुप्ताय नमो नमः। प्रबुद्धाय नमस्तुभ्यं स्थिराय परमात्मने। सभारूपाय ते नित्यं सभाया पतये नमः। नमः शिवाय साम्बाय ब्रह्मणे सर्वसाक्षिणे। नमस्ते रुद्रमन्यव उतोत इसवे नमः। नमस्ते अस्तु धन्वने कराभ्यां ते नमो नमः। या ते रुद्रशिवा तनु शान्ता तस्यै नमो नमः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय ते नमः। सहस्रपाणये तुभ्यं मेधुष्टमाय ते नमः। कपर्दिने नमस्तुभ्यं कालरूपाय ते नमः। नमस्ते चातशस्त्राय नमस्ते शूलपाणये। हिरण्यपाणये तुभ्यं हिरण्यपतये नमः। नमस्ते वृक्षरूपाय हरिकेशाय ते नमः। पशूनां पतये तुभ्यं पथीनां पतये नमः। पुष्टानां पतये तुभ्यं क्षेत्राणां पतये नमः। आतताविस्वरूपाय वनानां पतये नमः। रोहितायस्तपतये वृक्षाणां पतये नमः। नमस्ते मन्त्रिणे साक्षात् कक्षाणां पतये नमः। औषधीनां च पतये नमः साक्षात् परात्मने। उच्चैर्घोषाय देवाय पतीनां पतये नमः। सत्त्वानां पतये तुभ्यं घनानां पतये नमः। सहमानाय शान्ताय शङ्कराय नमो नमः। आधीनां पतये तुभ्यं व्याधीनां पतये नमः। ककुभाय नमस्तुभ्यं नमस्तेऽस्तु निसङ्गिणे। श्वेतानां पतये तुभ्यं धनानां पतये नमः। तस्कराणां नमस्तुभ्यं पतये पापहारिणे। वञ्चते परिवञ्चते स्थायुनां पतये नमः। नमो निचेरवे तुभ्यं अरण्यानां पतये नमः। उष्णीषिणे नमस्तुभ्यं नमस्ते परमात्मने। विस्तृताय नमस्तुभ्यं आसीनाय नमो नमः। शयनाय नमस्तुभ्यं सुसुप्ताय नमो नमः। प्रबुद्धाय नमस्तुभ्यं स्थिराय परमात्मने। सभारूपाय ते नित्यं सभाया पतये नमः। नमः शिवाय साम्बाय ब्रह्मणे सर्वसाक्षिणे। नमस्ते रुद्रमन्यव उतोत इसवे नमः। नमस्ते अस्तु धन्वने कराभ्यां ते नमो नमः। या ते रुद्रशिवा तनु शान्ता तस्यै नमो नमः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय ते नमः। सहस्रपाणये तुभ्यं मेधुष्टमाय ते नमः। कपर्दिने नमस्तुभ्यं कालरूपाय ते नमः। नमस्ते चातशस्त्राय नमस्ते शूलपाणये। हिरण्यपाणये तुभ्यं हिरण्यपतये नमः। नमस्ते वृक्षरूपाय हरिकेशाय ते नमः। पशूनां पतये तुभ्यं पथीनां पतये नमः। पुष्टानां पतये तुभ्यं क्षेत्राणां पतये नमः। आतताविस्वरूपाय वनानां पतये नमः। रोहितायस्तपतये वृक्षाणां पतये नमः। नमस्ते मन्त्रिणे साक्षात् कक्षाणां पतये नमः। औषधीनां च पतये नमः साक्षात् परात्मने। उच्चैर्घोषाय देवाय पतीनां पतये नमः। सत्त्वानां पतये तुभ्यं घनानां पतये नमः। सहमानाय शान्ताय शङ्कराय नमो नमः। आधीनां पतये तुभ्यं व्याधीनां पतये नमः। ककुभाय नमस्तुभ्यं नमस्तेऽस्तु निसङ्गिणे। श्वेतानां पतये तुभ्यं धनानां पतये नमः। तस्कराणां नमस्तुभ्यं पतये पापहारिणे। वञ्चते परिवञ्चते स्थायुनां पतये नमः। नमो निचेरवे तुभ्यं अरण्यानां पतये नमः। उष्णीषिणे नमस्तुभ्यं नमस्ते परमात्मने। विस्तृताय नमस्तुभ्यं आसीनाय नमो नमः। शयनाय नमस्तुभ्यं सुसुप्ताय नमो नमः। प्रबुद्धाय नमस्तुभ्यं स्थिराय परमात्मने। सभारूपाय ते नित्यं सभाया पतये नमः। नमः शिवाय साम्बाय ब्रह्मणे सर्वसाक्षिणे। नमस्ते रुद्रमन्यव उतो त इसवे नमः। नमस्ते अस्तु धन्वने कराभ्यां ते नमो नमः। या ते रुद्रशिवा तनु शान्ता तस्यै नमो नमः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय ते नमः। सहस्रपाणये तुभ्यं मेधुष्टमाय ते नमः। कपर्दिने नमस्तुभ्यं कालरूपाय ते नमः। नमस्ते चातशस्त्राय नमस्ते शूलपाणये। हिरण्यपाणये तुभ्यं हिरण्यपतये नमः। नमस्ते वृक्षरूपाय हरिकेशाय ते नमः। पशूनां पतये तुभ्यं पथीनां पतये नमः। पुष्टानां पतये तुभ्यं क्षेत्राणां पतये नमः। आतताविस्वरूपाय वनानां पतये नमः। रोहितायस्तपतये वृक्षाणां पतये नमः। नमस्ते मन्त्रिणे साक्षात् कक्षाणां पतये नमः। औषधीनां च पतये नमः साक्षात् परात्मने। उच्चैर्घोषाय देवाय पतीनां पतये नमः। सत्त्वानां पतये तुभ्यं घनानां पतये नमः। सहमानाय शान्ताय शङ्कराय नमो नमः। आधीनां पतये तुभ्यं व्याधीनां पतये नमः। ककुभाय नमस्तुभ्यं नमस्तेऽस्तु निसङ्गिणे। श्वेतानां पतये तुभ्यं धनानां पतये नमः। तस्कराणां नमस्तुभ्यं पतये पापहारिणे। वञ्चते परिवञ्चते स्थायुनां पतये नमः। नमो निचेरवे तुभ्यं अरण्यानां पतये नमः। उष्णीषिणे नमस्तुभ्यं नमस्ते परमात्मने। विस्तृताय नमस्तुभ्यं आसीनाय नमो नमः। शयनाय नमस्तुभ्यं सुसुप्ताय नमो नमः। प्रबुद्धाय नमस्तुभ्यं स्थिराय परमात्मने। सभारूपाय ते नित्यं सभाया पतये नमः। नमः शिवाय साम्बाय ब्रह्मणे सर्वसाक्षिणे। नमस्ते रुद्रमन्यव उतो त इसवे नमः। नमस्ते अस्तु धन्वने कराभ्यां ते नमो नमः। या ते रुद्रशिवा तनु शान्ता तस्यै नमो नमः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय ते नमः। सहस्रपाणये तुभ्यं मेधुष्टमाय ते नमः। कपर्दिने नमस्तुभ्यं कालरूपाय ते नमः। नमस्ते चातशस्त्राय नमस्ते शूलपाणये। हिरण्यपाणये तुभ्यं हिरण्यपतये नमः। नमस्ते वृक्षरूपाय हरिकेशाय ते नमः। पशूनां पतये तुभ्यं पथीनां पतये नमः। पुष्टानां पतये तुभ्यं क्षेत्राणां पतये नमः। आतताविस्वरूपाय वनानां पतये नमः। रोहितायस्तपतये वृक्षाणां पतये नमः। नमस्ते मन्त्रिणे साक्षात् कक्षाणां पतये नमः। औषधीनां च पतये नमः साक्षात् परात्मने। उच्चैर्घोषाय देवाय पतीनां पतये नमः। सत्त्वानां पतये तुभ्यं घनानां पतये नमः। सहमानाय शान्ताय शङ्कराय नमो नमः। आधीनां पतये तुभ्यं व्याधीनां पतये नमः। ककुभाय नमस्तुभ्यं नमस्तेऽस्तु निसङ्गिणे। श्वेतानां पतये तुभ्यं धनानां पतये नमः। तस्कराणां नमस्तुभ्यं पतये पापहारिणे। वञ्चते परिवञ्चते स्थायुनां पतये नमः। नमो निचेरवे तुभ्यं अरण्यानां पतये नमः। उष्णीषिणे नमस्तुभ्यं नमस्ते परमात्मने। विस्तृताय नमस्तुभ्यं आसीनाय नमो नमः। शयनाय नमस्तुभ्यं सुसुप्ताय नमो नमः। प्रबुद्धाय नमस्तुभ्यं स्थिराय परमात्मने। सभारूपाय ते नित्यं सभाया पतये नमः। नमः शिवाय साम्बाय ब्रह्मणे सर्वसाक्षिणे। नमस्ते रुद्रमन्यव उतो त इसवे नमः। नमस्ते अस्तु धनवने कराभ्यां ते नमो नमः। या ते रुद्रशिवा तनु शान्ता तस्यै नमो नमः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय ते नमः। सहस्रपाणये तुभ्यं मेधुष्टमाय ते नमः। कपर्दिने नमस्तुभ्यं कालरूपाय ते नमः। नमस्ते चातशस्त्राय नमस्ते शूलपाणये। हिरण्यपाणये तुभ्यं हिरण्यापतये नमः। नमस्ते वृक्षरूपाय हरिकेशाय ते नमः। पशूनां पतये तुभ्यं पथीनां पतये नमः। पुष्टानां पतये तुभ्यं क्षेत्राणां पतये नमः। आतताविस्वरूपाय वनानां पतये नमः। रोहितायस्तपतये वृक्षाणां पतये नमः। नमस्ते मन्त्रिणे साक्षात् कक्षाणां पतये नमः। औषधीनां च पतये नमः साक्षात् परात्मने। उच्चैर्घोषाय देवाय पतीनां पतये नमः। सत्त्वानां पतये तुभ्यं घनानां पतये नमः। सहमानाय शान्ताय शङ्कराय नमो नमः। आधीनां पतये तुभ्यं व्याधीनां पतये नमः। ककुभाय नमस्तुभ्यं नमस्तेऽस्तु निसङ्गिणे। श्वेतानां पतये तुभ्यं धनानां पतये नमः। तस्कराणां नमस्तुभ्यं पतये पापहारिणे। वञ्चते परिवञ्चते स्थायुनां पतये नमः। नमो निचेरवे तुभ्यं अरण्यानां पतये नमः। उष्णीषिणे नमस्तुभ्यं नमस्ते परमात्मने। विस्तृताय नमस्तुभ्यं आसीनाय नमो नमः। शयनाय नमस्तुभ्यं सुसुप्ताय नमो नमः। प्रबुद्धाय नमस्तुभ्यं स्थिराय परमात्मने। सभारूपाय ते नित्यं सभाय पतये नमः। नमः शिवाय साम्बाय ब्रह्मणे सर्वसाक्षिणे। श्रीसूतसंहितायां मुक्तिकाण्डे सभापतिस्तुतिः। श्रीप्रदोषस्तोत्रम्। श्रीशिवार्पणमस्तु। ॐ श्री शिवाय नमः।